नमः सर्वेभ्यः। व्योम संस्कृतपाठशालायाः लघुसिद्धान्तकौमुदी द्वितीयभागे प्रथमाध्यायस्य द्वितीयः पाठः सुप्रत्ययाः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। गतपाठे वयं प्रातिपदिकसंज्ञायाः विषये ज्ञातवन्तः। सुबन्तः शब्दः तत्र भागद्वयं भवति, प्रातिपदिकं तथा सुप्रत्ययः इति। प्रातिपदिकं नाम किम् इति बोधयितुं सूत्रद्वयं विद्यते अष्टाध्याय्याम्। अर्थवदधातुरप्रत्ययः प्रातिपदिकं, कृत्तद्धितसमासाश्च। प्रथमसूत्रेण धातुं प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा अर्थवच्छब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति उच्यते। अर्थात् ये अव्युत्पन्नाः शब्दाः सन्ति, कस्यचिन्नाम अथवा कस्यचित् पदार्थस्य वाचकः शब्दः यत्र प्रकृतिप्रत्ययविभागः प्रदर्शयितुं न शक्यते, तादृशानां शब्दानां अनेन सूत्रेण अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकसंज्ञा भवति। व्युत्पन्नाः केचन शब्दाः अपि प्रातिपदिकसंज्ञकाः भवन्ति, ते उच्यन्ते कृत्तद्धितसमासाश्च। कृत्प्रत्ययान्ताः शब्दाः, तद्धितप्रत्ययान्ताः शब्दाः एवं समासाः, एतेषां सर्वेषामपि कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा भवति। इदानीं प्रातिपदिकसंज्ञाम् आश्रित्य सुप् इति प्रत्ययाः दीयन्ते। प्रातिपदिकस्य सुप् प्रत्ययस्य च योजनेन सुबन्तः भवति। तर्हि सुप्रत्ययाः के इति इदानीं ज्ञातव्यमस्ति। तत्र सूत्रमस्ति, दीर्घं सूत्रं, किन्तु सूत्रे किमपि नास्ति, प्रत्ययानाम् आवलिः अस्ति। स्वौजसमौट् छष्टाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोसां ञोस्सुप् इति सूत्रं। तत्र चतुर्थाध्यायस्य प्रथमपादे द्वितीयम् इदं सूत्रं। तत्र लघुसिद्धान्तकौमुद्यां पृथक्कृत्य दीयते। सु औ जस्, स्वौजस् इति प्रथमा। औट् शस्, स्वौजसमौट् छस्, तत्र सन्धिः अस्ति, द्वितीया। औट् शस् इति द्वितीया। टाभ्यां भिस् इति तृतीया। ङेभ्यां भ्यस् इति चतुर्थी। ङसिभ्यां भ्यस् इति पञ्चमी। ङस् ओस् आम् इति षष्ठी। ङि ओस् सुप् इति सप्तमी। एवं सप्तविभक्तयः याः सन्ति, प्रथमा द्वितीया इति, तत्र प्रत्येकं विभक्तौ एवं त्रयः प्रत्ययाः भवन्ति। सु औ जस्, औट् शस्, टाभ्यां भिस्, ङेभ्यां भ्यस्, ङसिभ्यां भ्यस्, ङस् ओस् आम्, ङि ओस् सुप्। तदेव आहत्य इदं सूत्रमस्ति। अत्र ञाप्रातिपदिकात् इति अधिकारः, प्रत्ययः इत्यधिकारः, परः इत्यधिकारः, आद्युदात्तः इत्यधिकारः, ततः सु औजस् इत्यादि समस्तपदं प्रथमाविभक्तौ एकवचने अस्ति। सुप् प्रत्ययविधायकम् इदं सूत्रं भवति। अत्रैव प्रत्याहारः, आदौ सु इति आरभ्य अन्ते पकारपर्यन्तं
प्रत्याहारः एव सुप् इति उच्यते। सामान्यतः अस्माभिः प्रत्याहाराः ज्ञायन्ते। प्रथमभागे माहेश्वरसूत्रेषु आदिरन्त्येन सहेता इति सूत्रेण कृताः प्रत्याहाराः दृष्टाः। अन्त्येन इता सहितः आदिः, अत्र अन्त्येन पकारेण सहितः आदिः सु इति मध्यगानां स्वस्य च संज्ञा भवति। एवं च सुप् इति अयं प्रत्याहारः एकविंशतेः प्रत्ययानां संज्ञा भवति। सुप् इति सप्तमी विभक्तौ बहुवचनप्रत्ययः अपि अस्ति। तत्र कुत्र केवलं सुप् गृह्यते, कुत्र प्रत्याहारः इति सन्देहः स्यात्। किन्तु सामान्यतः यत्र सुप् ग्रहणमस्ति तत्र प्रत्याहारस्यैव ग्रहणं क्रियते पाणिनिना। यदि तु स एकः प्रत्ययः एव वक्तव्यः तर्हि तत्र किञ्चित् अन्यत् ज्ञापकं स्यात्, अत्र केवलस्य अस्य ग्रहणमिति। सामान्यतः तु सुप् इत्युक्ते प्रत्याहारः एव एतेषाम् एकविंशतेः प्रत्ययानां भवति। स्वौजसमोच्छष्टाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोसां ञियोः सुप्। अस्मिन् वर्गे प्रथमं कार्यं भवद्भिः करणीयम् अस्य सूत्रस्य कण्ठस्थीकरणम्। एतद्विना के सुप्रत्ययाः इति ज्ञानं विना वयम् अग्रे गन्तुं न शक्नुमः। एवं संहितया एव करणीयमिति नास्ति, पृथक् कृत्य वा एते प्रत्ययाः इति ज्ञातं भवेत्। सु औजस् अम् औक्ष्यस् इति पृथक् पृथक् अपि प्रत्ययानां ज्ञानं भवेत्, सूत्रस्य पठनम् अपि ज्ञातं भवेत्। इदानीम् अस्य सूत्रस्य कः अर्थः इति दीयते लघुसिद्धान्तकौमुद्यां। ण्यन्तादाबन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः स्युः इति सूत्रार्थः। वस्तुतः अत्र सूत्रार्थं ज्ञातुं त्रयः अधिकाराः ज्ञातव्याः। अस्मिन् सूत्रे ये त्रयः सन्ति, प्रत्ययः इति अधिकारः, परश्च इत्यधिकारः, ञाप्रातिपदिकात् इत्यपि अधिकारः। एतेषां त्रयाणाम् अर्थं ज्ञात्वा अत्र योजयामः चेत् सूत्रार्थः सिद्ध्यति। वस्तुतः अत्र चतुर्थः अधिकारः अपि अस्ति, आद्युदात्तश्च इति। प्रत्ययः परश्च आद्युदात्तश्च इति सूत्रत्रयं तृतीयाध्यायस्य आदौ दीयते। तेन सुप्रत्ययाः आदि उदात्तस्वरयुक्ताः इति उच्यन्ते। इदमपि अस्माभिः प्रथमभागे दृष्टम्। उदात्त अनुदात्त स्वरित इति स्वराः भवन्ति। एतेषाम् उपयोगः इदानीन्तनकाले तु वैदिकप्रयोगेषु एव भवति। तत्र सुप्रत्ययानाम् आद्युदात्तस्वरः भवति इति तेन अधिकारेण उच्यते। लघुसिद्धान्तकौमुद्यां वैदिकप्रयोगाः न विमृश्यन्ते, केवलं लौकिकप्रयोगाणामेव विमर्शः अस्ति इत्यतः अयम् अधिकारः अत्र न स्वीकृतः। त्रयः अधिकाराः तु सन्ति। एतेषां प्रत्येकम् अर्थं दृष्ट्वा सूत्रार्थं प्रति आगच्छामः। तत्र ज्ञाप्रातिपदिकात् इति चतुर्थाध्याये प्रथमपादे प्रथमं सूत्रम्। अत्र सु औजस् इति द्वितीयं सूत्रं, ततः पूर्वतनं सूत्रं चतुर्थाध्यायस्य प्रथमं सूत्रमस्ति ञाप्रातिपदिकात् इति। ण्यन्तादाबन्तात् प्रातिपदिकाच्च इति आपञ्चमपरिसमाप्तेः अधिकारः इति सूत्रार्थः सिद्धान्तकौमुद्यां दीयते। लघुसिद्धान्तकौमुद्याम् अस्य सूत्रस्य पृथगर्थः न दत्तः, स्पष्टमस्ति इति मत्वा न दत्तं स्यात्। अधिकारसूत्रम् अस्ति इदम्। ङी आप् प्रातिपदिकात् इति एकमेव पदं पञ्चमी विभक्तौ
एकवचनान्तमस्ति। अधिकारसूत्रम् इतः आरभ्य आपञ्चमपरिसमाप्तेः अर्थात् पञ्चमाध्यायस्य समाप्तिपर्यन्तं। पञ्चमाध्याये चतुर्थपादे 160 सूत्राणि सन्ति। तत्र अन्तिमसूत्रपर्यन्तम् अर्थात् अष्टाध्याय्याः चतुर्थाध्यायं पञ्चमाध्यायं च सम्पूर्णम् अभिव्याप्य अयम् अधिकारः अस्ति ज्ञाप्रातिपदिकात्। कः अर्थः? इतः परं ये ये प्रत्ययाः उच्यन्ते ते ञन्ताद् आबन्तात् प्रातिपदिकाच्च परतः भवन्ति. So pratyayas given in this adhikara will be added to a gnanta, an abanta or a pratipadika. प्रातिपदिकम् इत्यस्य अर्थः तु अस्माभिः ज्ञायते। अर्थवदधातुरप्रत्ययः प्रातिपदिकं कृत्तद्धिरसमासाश्च इति। तत्र ज्ञाप् इत्यस्य कः अर्थः इति चेत् ङी आप् इति छेदः। ङी इत्युक्ते ङीप् ङीष् ङीन् इति त्रयः स्त्रीप्रत्ययाः सन्ति। वयं जानीमः किल, यथा कुम्भकारः कुम्भं करोति इति कुम्भकारः। तत्रैव यदि स्त्री कुम्भं करोति तदा कुम्भकारी इति भवति। तत्र कुम्भकार शब्दात् ङीप् इति प्रत्ययं योजयामः चेत् कुम्भकारी इति ईकारान्तः भवति। एवमेव ईकारान्तस्त्रीलिङ्गशब्दाः ये ये सन्ति ते सर्वे प्रायेण ञन्ताः। ञन्ताः इत्युक्ते एतेषु त्रिषु कश्चित् प्रत्ययः अन्ते भवति इत्यर्थः। ङीप् ङीष् ङीन् त्रिषु प्रत्ययेषु सामान्यं कामन् फैक्टर् किमस्ति? ङी इति अस्ति। तदेव ङी इत्युच्यते। सो त्रयाणां स्त्रीप्रत्ययानां सामान्येन ग्रहणं ङी इति भवति। एवमेव आप् इति टाप् डाप् चाप् इति त्रयाणां स्त्रीप्रत्ययानां सामान्येन ग्रहणं भवति। अत्र एतेषु त्रिषु सामान्यः अंशः कामन् फैक्टर् किमस्ति? आप् आप् आप्। अतः आप् इत्युक्ते एते त्रयः प्रत्ययाः यत्र अन्ते भवन्ति। प्रायेण आकारान्तस्त्रीलिङ्गशब्दाः आबन्ताः इति उच्यन्ते। ईकारान्तस्त्रीलिङ्गशब्दाः प्रायेण ञन्ताः भवन्ति। एवं च ञन्तात् आबन्तात् प्रातिपदिकाच्च वक्ष्यमाणाः प्रत्ययाः भवन्ति इति अस्य अधिकारस्य अर्थः। अत्र ञन्तात् आबन्तात् इत्यस्य विशिष्टः अर्थः अस्ति। किमर्थम् इति तत्तु कदाचित् अग्रे वयं पश्यामः। एतावता अस्माभिः किं ज्ञातव्यं? प्रातिपदिकात् प्रत्ययाः भवन्ति। अस्मिन् अधिकारे अस्यैव अधिकारस्य अग्रिमं सूत्रमस्ति सु औजस् इति। तर्हि ते सु औजस् इत्यादि सुप्रत्ययाः कुत्र करणीयाः इति चेत् प्रातिपदिकात् परतः ते करणीयाः इत्यर्थः अस्माद् अधिकारात् लभ्यते। द्वितीयः अधिकारः प्रत्ययाधिकारः। प्रत्ययाधिकारः तृतीयाध्यायस्य आदौ प्रथमपादे प्रथमसूत्रत्वेन दीयते। अष्टाध्याय्याः दीर्घतमः अधिकारः अयम्। द बिग्गेस्ट अधिकार in the अष्टाध्यायी is the प्रत्ययाधिकार। आपञ्चमपरिसमाप्तेः अधिकारोऽयम्। सो तृतीयाध्यायादारभ्य पञ्चमाध्यायस्य अन्तपर्यन्तं तृतीय चतुर्थ पञ्चम अध्यायेषु त्रिषु अपि प्रत्ययाधिकारः भवति। कः अर्थः? एतेषु त्रिषु अध्यायेषु ये ये विधीयन्ते तेषां सर्वेषामपि
प्रत्ययः इति संज्ञा भवति. So संज्ञाधिकारः. So anything which is given in these three adhikaras will be labeled as a pratyaya. So संस्कृत भाषायां ये प्रत्ययाः सन्ति ते सर्वे अपि एतेषु त्रिषु अध्यायेषु दत्ताः सन्ति पाणिनिना. सप्तविधाः प्रत्ययाः अस्मिन् अधिकारे विधीयन्ते. सामान्यज्ञानार्थं पश्यामः. तृतीयाध्यायस्य आदौ सनादिप्रत्ययाः सन्ति. सन्, णिच् इत्यादि 12 प्रत्ययाः सनादयः. ततः परं विकरणप्रत्ययाः दीयन्ते. वयं जानीमः तिङन्तेषु 10 गणाः सन्ति. भिन्नेषु गणेषु भिन्नाः विकरणाः भवन्ति. भिन्नेषु लकारेषु विकरणाः भवन्ति. ते सर्वे अत्रैव तृतीयाध्यायस्य प्रथमपादे दीयन्ते. विकरणप्रत्ययानन्तरं तृतीयाध्यायस्य प्रथमपादे 91तमसूत्रादारभ्य चतुर्थपादे अन्तपर्यन्तं कृत् प्रत्ययाः दीयन्ते. So almost the entire Tritiya except one bit in the beginning and one bit at the end प्रायेण तत्र कृत् प्रत्ययाः दीयन्ते. ततः अन्ते तृतीयाध्याये चतुर्थपादस्य अन्ते तिङ् प्रत्ययाः तेषाम् आदेशाः दीयन्ते. एवं च किं जातं पूर्णे तृतीयाध्याये सनादयः विकरणाः कृत्प्रत्ययाः तिङ्प्रत्ययाश्च दीयन्ते. ततः चतुर्थाध्याये आदौ ज्ञाप्रातिपदिकात् इति अधिकारस्य योजनमपि भवति. प्रातिपदिकेभ्यः एते प्रत्ययाः भवन्ति. सुप् प्रत्ययाः भवन्ति. ततः चतुर्थाध्याये स्त्री प्रत्ययाः दीयन्ते 77तमसूत्रपर्यन्तं. ततः अग्रे सर्वेपि तद्धितप्रत्ययाः. So from 4176 till the end of 5th chapter, the entire range is dedicated to तद्धित प्रत्ययाः. एवं च सप्तविधाः प्रत्ययाः अष्टाध्याय्यां दीयन्ते. एतान् सर्वान् अपि अभिव्याप्य प्रत्ययः इत्यधिकारः तिष्ठति. प्रत्ययः इत्युक्त्वा झटिति परश्च इत्यपि वदति पाणिनिः. तत्रैव तृतीयाध्याये प्रथमपादे द्वितीयं सूत्रम् अयमपि तथा इति सिद्धान्तकौमुदी. कः अर्थः? पूर्वं किमुक्तम्? आपञ्चमपरिसमाप्तेः अधिकारः प्रत्ययाधिकारः. अयमपि परः इत्यधिकारः अपि तथा इत्युक्ते पञ्चमाध्यायपरिसमाप्तिपर्यन्तम् अधिकारः अस्ति. इयं परिभाषा. प्रत्ययः भवति अस्मिन् अधिकारे यद्यदुच्यते सः सर्वोऽपि प्रत्ययः इति उक्तं. सः प्रत्ययः कुत्र भवेत् इति प्रश्ने परः भवति. यस्माद् विहितः तस्य आदौ न भवति, मध्ये न भवति, किन्तु परः भवति इति बोधयितुं परश्च इत्यधिकारः. प्रत्ययाधिकारे विधीयमानाः प्रत्ययाः प्रकृतेः परतः दे बिकम् अ सफिक्स्. प्रत्यय इत्यस्य आङ्ग्लभाषया सफिक्स् इति वदन्ति, किन्तु वस्तुतः सफिक्स् इत्युक्ते सः अर्थः कथं भवति? परश्च इत्यधिकारेण लभ्यते. यतोहि प्रत्ययः परतः भवन्ति, अतः सफिक्स् इति नाम तत्र सङ्गच्छते. इदानीं वयं प्रतिगच्छामः. तत्र अस्माकं सूत्रं किमस्ति? स्वौजसमौण्ट् इति. तत्र इदानीं सूत्रार्थं पश्यामः चेत् ण्यन्ताद् आबन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः स्युः इति सूत्रार्थः. स्वादयः सु आदयः अर्थात् सु आरभ्य ङि ओस् सुप् पर्यन्तम् अपि प्रत्ययाः. कथं प्रत्ययाः?
प्रत्ययाधिकारे उक्ताः अतः प्रत्ययाः भवन्ति। ते कुत्र भवन्ति? परे, परतः भवन्ति। दे आर् एडेड् आफ्टर्। आफ्टर् वाट्? कस्मात् परे भवन्ति? न्याप्रातिपदिकात्। न्यन्तात्, आबन्तात्, प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः भवन्ति इति अस्य सूत्रस्य अर्थः। एवं च एते सुप् प्रत्ययाः 21 प्रत्ययाः सु औ जस् अम् औट् शस् टाभ्यां भिस् ङेभ्यां भ्यस् ङसिभ्यां भ्यस् ङस् ओस् आम् ङि ओस् सुप्। एते प्रत्ययाः प्रातिपदिकात् परतः भवन्ति इति अस्माभिः ज्ञातम्। अद्यतनपाठस्य अयं सारांशः। स्वौजसमोच्छष्टाभ्यां भिस्ङेभ्यां भ्यस् ङसिभ्यां भ्यस् ङसोसां ञोस्सुप् इत्यनेन सूत्रेण 21 प्रत्ययाः विधीयन्ते। तेषां सुप् इति प्रत्याहारेण ग्रहणं भवति। एते प्रत्ययसंज्ञकाः प्रातिपदिकात् परतः भवन्ति। इदमेव लघुसिद्धान्तकौमुद्यां दीयते। आदौ स्वौजस् इति सूत्रं, तत्र सु औजस् इति प्रथमा इत्यादि दत्वा ततः ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यधिकृत्य एतेषां त्रयाणाम् अधिकाराणां बलेन ञन्तादाबन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः स्युः। इदम् अवधातव्यम्। इयं पङ्क्तिः ञन्तादाबन्तात् इति यद् वाक्यं दीयते, कस्य सूत्रस्य अर्थः? परश्च इति सूत्रादनन्तरं दीयते, किन्तु परश्च इति सूत्रस्य अयमर्थः न। अयम् अर्थः सुऔजस् इति सूत्रस्य भवन्ति। सुऔजस् इति सूत्रम् उक्त्वा एते अधिकाराः तत्र सन्ति, अतः स्वौजसमौट् इति सूत्रस्य अर्थः एवं भवति इति लघुसिद्धान्तकौमुद्याम् उच्यते। अग्रिमवर्गे वयं सुप् प्रत्ययानां विभागः, अस्मिन् सूत्रे केवलं सु औजस् इत्यादि 21 प्रत्ययाः एव दत्ताः, तेषां विभक्तिः वचनम् इत्येवं विभागः कथं भवति इति अग्रिमपाठे वयं पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।